वेः पादविहरणे वेः पादविहरणे वेः पादविहरणे प्रोपाभ्यां समर्थाभ्यां प्रोपाभ्यां समर्थाभ्याम् अनुपसर्गाद्वा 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 अपह्नवे ञः अपह्नवेज्ञः अपह्नवेज्ञः अकर्मकाच्च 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 सम्प्रतिभ्यामनाध्याने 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 भासनोपसम्भाषा ज्ञानयत्नविमत्युपमन्त्रणेषु वदः भासनोपसम्भाषा ज्ञानयत्नविमत्युपमन्त्रणेषु वदः भासनोपसम्भाषा ज्ञानयत्नविमत्युपमन्त्रणेषु वदः व्यक्तवाचां समुच्चारणे व्यक्तवाचां समुच्चारणे व्यक्तवाचां समुच्चारणे अनोरकर्मकात् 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 विभाषा विप्रलापे विभाषा विप्रलापे विभाषा विप्रलापे अवाद्ग्रह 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 समः प्रतिज्ञाने समः प्रतिज्ञाने समः प्रतिज्ञाने उदश्चरः सकर्मकात् उदश्चरः सकर्मकात् उदश्चरः सकर्मकात् समस्तृतीया युक्तात् समस्तृतीया युक्तात् समस्तृतीया युक्तात् दानश्च साचेच्चतुर्थ्यर्थे दानश्च साचेच्चतुर्थ्यर्थे दानश्च साचेच्चतुर्थ्यर्थे उपाद्यमः स्वकरणे उपाद्यमस्वकरणे उपाद्यमस्वकरणे न्याश्रुस्मृदृशां सनः ज्ञाश्रस्मृदृशां सनः ज्ञाश्रस्मृदृशां सनः नानोर्ज्ञः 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 प्रत्याङ्भ्यां श्रुवः प्रत्याङ्भ्यां श्रुवः प्रत्याङ्भ्यां श्रुवः शदेशितः शदेशितः शदेशितः